अथ चतुश्चत्वारिंशः सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामधनुर्धरः रक्तमाल्याम्बरधरः स्रग्वीरुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुः शक्रधनुः प्रख्यम् महद्रुचिरसायकम् विस्फारयाणो वेगेन वज्राशनिसमस्वनम् तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रथेन खरयुक्तेन तमागतमुदीक्ष्य सः हनूमान् वेगसम्पन्नो जहर्षचननाद च तन्तोरणविटङ्कस्थम् हनूमन्तम् महाकपिम् जम्बुमाली महातेजा विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैर्दशभिस्तु कपीश्वरम् तस्य तच्छुषुभे ताम्रम् शरेणाभिहतम् मुखम् शरदीवाम्बुजम् फुल्लम् विद्धम् भास्कररश्मिना तत्तस्य रक्तम् रक्तेन रञ्जितम् शुशुभे मुखम् यथाकाशे महापद्मम् सिक्तम् काञ्चन बिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलाम् ददर्श महतीम् शिलाम् तरसा ताम् समुत्पाट्य चिक्षेपजववद्बली ताम् शरैर्दशभिः क्रुद्धस्ताडयामास राक्षसः विपन्नम् कर्म तद्दृष्ट्वा हनूमांश्चण्डविक्रमः सालम् विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तम् कपिम् दृष्ट्वा सालवृक्षम् महाबलम् चिक्षेपसु बहून् बाणान् जम्बुमाली महाबलः सालम् चतुर्भिश्चिच्छेदवानरम् पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तुस्तनान्तरे सशरैः पूरिततनुः क्रोधेन महतावृतः तमेव परिघम् गृह्य भ्रामयामास वेगितः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिघम् पातयामास जम्बुमालेर्महोरसी तस्य चैव शिरो नास्ति न बाहूजानुनी न च न धनुर्न रथो नाश्वास्तत्रादृश्यन्त नेषवः सह तस्तरसा तेन जम्बुमाली महारथः पपात निहतो भूमौ चूर्णिताङ्ग इव द्रुमः जम्बुमालिम् सुनिहतम् किङ्करांश्च महाबलान् चुक्रोध रावणः श्रुत्वा क्रोधसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशाशु निशाचरेश्वरः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 44 सर्गः।